नमो अरिहन्ताणं नमो सिद्धाणं नमो आर्यरियाणं नमो वच्छायाणं नमो लोये सर्वसाहुणं एषु पञ्चणमुक्कारो सर्वपावपणासनो मङ्गलानं च सर्वेसिं पढमं हवै मङ्गलम्। भक्तामर प्रणतमौलिमणि प्रवाणा उद्योतकं दलितपापतमोवितानं सम्यक् प्रणम्य जिनपादयुगं युगादा वालम्बनं भवजले पततां जनानाम् भवजले पततां जनानाम्। यः संस्तुतः सकलवाङ्मयः तत्त्वबोधात् उद्भूतबुद्धिपटुभिः सुरलोकनाथैः स्तोत्रैर्जगत्त्रितयचित्तहरैरुदारैः स्तोष्यैकिलाहमपि तं प्रथमं जिनेन्द्रम् स्तोष्यैकिलाहमपि तं प्रथमं जिनेन्द्रम्। बुद्ध्या विनापि विबुधार्चितपादपीठ स्तोतुं समुद्यतमतिर्विगतत्रपोऽहम् बालं विहाय जलसंस्थितमिन्दुबिम्बम् अन्यः क इच्छति जनः सहसा ग्रहीतुम् अन्यः क इच्छति जनः सहसा ग्रहीतुम्। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमः सुरगुरु गतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वा तरीतुमलमं मुनिधिं भुजाभ्याम् को वा तरीतुमलमं मुनिधिं भुजाभ्याम्।
संस्तवं विगतशक्तिरपि प्रवृत्तः प्रीत्यात्मवीर्यमविचार्य मृगो मृगेन्द्रं नाभ्येति किं निजशिशुः परिपालनार्थं नाभ्येति किं निजशिशुः परिपालनार्थम् अल्पश्रुतं श्रुतवतां परिहासधाम त्वद्भक्तिरेव मुखरीकुरुते बलान्मा यत्कोकिलः किल मधो मधुरं विरोति तच्चारुच्युतकलिका निकरैकहेतुः तच्चारुच्युतकलिका निकरैकहेतुः तत्संस्तवेन भवसन्तति सन्निबद्धं पापं क्षणात् क्षयमुपैति शरीरभाजाम् आक्रान्तलोकमलिनीलमशेषमाशु सूर्यांशु भिन्नमिव शार्वरमन्धकारम् सूर्यांशु भिन्नमिव शार्वरमन्धकारम् मत्वेति नाथ तव संस्तवनं मयेदम् आरभ्यते तनुधियापि तव प्रभावात् चेतो हरिष्यति सतां नलिनीदलेषु मुक्ताफलद्युतिमुपैति ननूदबिन्दुः मुक्ताफलद्युतिमुपैति ननूदबिन्दुः आस्तां तव स्तवनमस्तसमस्तदोषम् तत्सङ्कथापि जगतां दुरितानि हन्ति दूरे सहस्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी पद्माकरेषु जलजानि विकासभाञ्जी नात्यद्भुतं भुवनभूषण भूतनाथ भूतैर्गुणैर्भुवि भवन्तमभिष्टुवन्तः तुल्या भवन्ति भवतो ननु तेन किं वा भूत्याश्रितं यैहनात्मसमं करोति भूत्याश्रितं यैहनात्मसमं करोति दृष्ट्वा भवन्तमनि
विविधरागरुचिभिः परमाणुभिस्त्वं निर्मापितश्रीभुवनैकललामभूत तावन्त एव खलु ते प्रणवः पृथिव्यां यत्ते समानमपरं न हि रूपमस्ति यत्ते समानमपरं न हि रूपमस्ति। वक्त्रं क्वते सुरनरोरगनेत्रहारी निःशेषनिर्जितजगत्त्रितयोपमानम् बिम्बं कलङ्कमलिनं क्वनिशाकरस्य यद्वासरे भवति पाण्डुपलाशकल्पम् यद्वासरे भवति पाण्डुपलाशकल्पम्। सम्पूर्णमण्डल शशाङ्ककलाकलाप शुभ्रा गुणास्त्रिभुवनं कवलङ्घयन्ति ये संश्रितास्त्रिजगदीश्वरनाथमेकं कस्तान्निवारयति सञ्चरतो यथेष्टम् कस्तान्निवारयति सञ्चरतो यथेष्टम्। चित्रं किमत्र यदि ते त्रिदशाङ्गनाभिर्नीतं मनागपि मनो न विकारमार्गम् कल्पान्तकालमरुताचलिताचलेन किं मन्दराद्रिशिखरं चलितं कदाचित् किं मन्दराद्रिशिखरं चलितं कदाचित्। निर्धूमवर्तिरपवर्जिततैलपूरः कृत्स्नं जगत्त्रयमिदं प्रकटीकरोषि गम्यो न जातुमर्तां चलिताचलाना दीपोपरस्त्वमसि नाथ जगत्प्रकाशः दीपोपरस्त्वमसि नाथ जगत्प्रकाशः। नास्तं कदाचिदुपयासि न राहुगम्यः स्पष्टे करोषि सहसा युगपज्जगन्ति नाम्बोदरोदरनिरुद्धमहाप्रभावः सूर्यातिशायि महिमासि मुनीन्द्रलोके सूर्यातिशायि महिमासि मुनीन्द्रलोके।
चलितमोहमहान्धकारम् गम्यं न राहुवदनस्य न वारिदानाम् विभ्राजते तव मुखाब्जमनल्पकान्ति विद्योतयज्जगदपूर्वशशाङ्कबिम्बम् विद्योतयज्जगदपूर्वशशाङ्कबिम्बम् किं शर्वरीषु शशिनान्वि विवस्वता वा युष्मन्मुखेन्दुदलितेषु तमस्सु नाथ निष्पन्नशालिवनशालिनि जीवलोके कार्यं कियज्जलधरैर्जलभारनम्रैः कार्यं कियज्जलधरैर्जलभारनम्रैः ज्ञानं यथा त्वयि विभाति कृतावकाशम् नैवं तथा हरिहरादिषु नायकेषु तेजस्फुरन्मणिषु याति यथा महत्त्वम् नैवं तु काचशकले किरणाकुलेऽपि नैवं तु काचशकले किरणाकुलेऽपि मन्येवरं हरिहरादय एव दृष्टा दृष्टेषु येषु हृदयं त्वयि तोषमीति किं वीक्षितेन भवता भुवि येन नान्यः कश्चिन्मनो हरति नाथ भवान्तरेऽपि कश्चिन्मनो हरति नाथ भवान्तरेऽपि स्त्रीणां शतानि शतशो जनयन्ति पुत्रान् नान्यासु तं त्वदुपमं जननी प्रसूता सर्वादिशो ददति भानि सहस्ररश्मिं प्राच्येव दिग्जनयति स्फुरदंशुजालम् प्राच्येव दिग्जनयति स्फुरदंशुजालम् त्वामां मनन्ति मुनयः परमं पुमांसम् आदित्यवर्णममलं तमसः पुरस्तात् त्वामेव सम्यगुपलभ्य जयन्ति मृत्युं नान्यः शिवः शिवपदस्य मुनीन्द्रपन्थाः नान्यः शिवः शिवपदस्य मुनीन्द्रपन्थाः
व्ययं विभुमचिन्त्यमसङ्ख्यमाद्यम् ब्रह्माणमीश्वरमनन्तमनङ्गकेतुम् योगीश्वरं विदितयोगमनेकमेकम् ज्ञानस्वरूपममलं प्रवदन्ति सन्तः ज्ञानस्वरूपममलं प्रवदन्ति सन्तः बुद्धस्त्वमेव विबुधार्चित बुद्धिबोधात् त्वं शङ्करोऽसि भुवनत्रयशङ्करत्वात् दातासि धीर शिवमार्गविधेर्विधानात् व्यक्तं त्वमेव भगवन् पुरुषोत्तमोऽसि त्वमेव भगवन् पुरुषोत्तमोऽसि तुभ्यं नमस्त्रिभुवनार्चि हराय नाथ तुभ्यं नमः क्षितितलामलभूषणाय तुभ्यं नमस्त्रिजगतः परमेश्वराय तुभ्यं नमो जिनभवोदधिशोषणाय तुभ्यं नमो जिनभवोदधिशोषणाय विस्मयोऽत्र यदि नाम गुणैरशेषैस्त्वं संश्रितो निरवकाशतया मुनीश दोषैरुपात्तविविधाश्रयजातगर्वैः स्वप्नान्तरेऽपि न कदाचिदपेक्षितोऽसि स्वप्नान्तरेऽपि न कदाचिदपेक्षितोऽसि उच्चैरशोकतरुसंश्रितमुन्मयूखम् आभाति रूपममलं भवतो नितान्तम् स्पष्टोल्लसत् किरणमस्ततमोवितानम् बिम्बं रवेरिव पयोधर पार्श्ववर्ती बिम्बं रवेरिव पयोधर पार्श्ववर्ती सिंहासने मणिमयूखशिखा विचित्रे विभ्राजते तव वपुः कनकावदातम् बिम्बं वियद् विलसदंशुलतावितानम् तुङ्गोदयाद्विशिरसीव सहस्ररश्मेः तुङ्गोदयाद्विशिरसीव सहस्ररश्मेः
चारुशोभम् विभ्राजते तव वपुः कलधौतकान्तम् उद्यत् शशाङ्कशुचिनिर्झरवारिधारम् उच्चैस्तटं सुरगिरेरिव शातकम्भम् उच्चैस्तटं सुरगिरेरिव शातकम्भम् छत्रत्रयं तव विभाति शशाङ्ककान्तम् उच्चैस्थितं स्थगितभानुकर प्रतापम् मुक्ताफलप्रकरजालविवृद्धशोभम् प्रख्यापयत् त्रिजगतः परमेश्वरत्वम् प्रख्यापयत् त्रिजगतः परमेश्वरत्वम् उन्निद्रहे मनव पङ्कजपुञ्जकान्ति पर्युल्लसन्नखमयूखशिखाभिरामौ पादौ पदानि तव यत्र जिनेन्द्रदत्तः पद्मानि तत्र विबुधः परिकल्पयन्ति पद्मानि तत्र विबुधः परिकल्पयन्ति इत्थं यथा तव विभूतिरभुज्जिनेन्द्र धर्मोपदेशनविधौ न तथा परस्य यादृक्प्रभा दिनकृतः प्रहतान्धकारा तादृक् कुतो ग्रहगणस्य विकासिनोऽपि तादृक् कुतो ग्रहगणस्य विकासिनोऽपि ोत्तन्मदामिलविलोलकपोलमूल मत्तभ्रमत् भ्रमरनादविवृद्धकोपम् ऐरावताभविभमुद्धतमापतन्तम् दृष्ट्वा भयं भवति नो भवदाश्रितानाम् दृष्ट्वा भयं भवति नो भवदाश्रितानाम् भिन्नेभकुम्भगलदुज्ज्वलशोणिताक्त मुक्ताफल प्रकरभूषितभूमिभागः बद्धक्रमः क्रमगतं हरिणाधिपोऽपि नाक्रामति क्रमयुगाचलसंश्रितं ते नाक्रामति क्रमयुगाचलसंश्रितं ते
रक्तेक्षणं समदकोकिलकण्ठनीलम् क्रोधोद्धतं फणिनमुत्कलमापतन्तम् आक्रामति क्रमयुगेन निरस्तशङ्कः तन्नामनागदमणि हृदयस्य पुंसः त्वन्नामनागदमणि हृदयस्य पुंसः वल्गतुरङ्गगजगर्जितभीमनादम् आजौ बलं बलवतामपि भूपतीनाम् उद्यद्दिवाकरमयूखशिखापविद्धम् तत्कीर्तनात्तमयिवाशुभिदामुपैति तत्कीर्तनात्तमयिवाशुभिदामुपैति कुन्ताग्रभिन्नगजशोणितवारिवाह वेगावतारतरणातुरयोधभीमे युद्धे जयं विजितदुर्जयजेयपक्षाः त्वत्पादपङ्कजवनाश्रयिणो लभन्ते त्वत्पादपङ्कजवनाश्रयिणो लभन्ते अम्भोनिधौ क्षुभितभीषणनक्रचक्र पाठीनपीठभयदोल्बणबाणवाग्नम् रङ्गतरङ्गशिखरस्थितयानपात्राः त्रासं विहाय भवतः स्मरणात् व्रजन्ति त्रासं विहाय भवतः स्मरणात् व्रजन्ति उद्भूतभीषणजलोधरभारभुग्नाः शोचां दशामुपगताश्रुतजीविताशाः त्वत्पादपङ्कजरजोऽमृतदिग्धदेहा मर्त्या भवन्ति मकरध्वजतुल्यरूपाः मर्त्या भवन्ति मकरध्वजतुल्यरूपाः आपादकण्ठमुरुशृङ्खलवेष्टिताङ्गा गाढं बृहन्निगडकोटिनिघृष्टजङ्घाः त्वन्नाममन्त्रमनिशं मनुजा स्मरन्तः सत्यस्वयं विगतबन्धभया भवन्ति
स्वयं विगतबन्धभया भवन्ति। मत्तद्विपेन्द्रमृगराजदवानलाहि सङ्ग्रामवारिधि महोदरबन्धनोत्थम् तस्याशुनाशमुपयाति भयं ह्येव यस्तावकं स्तवमिमं मतिमानधीते। यस्तावकं स्तवमिमं मतिमानधीते। स्तोत्रस्रजं तव दिनेन्द्रगुणैर्निबद्धाम् भक्त्या मया रुचिरवर्णविचित्रपुष्पाम् धत्ते जनो यैह कण्ठगतामजस्रम् तं मानतुङ्गमवशा समुपैति लक्ष्मीः। तं मानतुङ्गमवशा समुपैति लक्ष्मीः। गम्भीरताररवपूरितदिग्विभागः त्रैलोक्यलोकशुभसङ्गमभूतिदक्षः सद्धर्मराजजयघोषणघोषकः सन् हे दुन्दुभिर्ध्वनति ते यशसः प्रवादी। हे दुन्दुभिर्ध्वनति ते यशसः प्रवादी। मन्दारसुन्दरनमेरुसुपारिजात सन्तानकादिकुसुमोत्तरवृष्टिरुद्धा गन्धोदबिन्दुशुभमन्दमरुत्प्रपाता दिव्यादिव पतति ते वचसां ततिर्वा। दिव्यादिव पतति ते वचसां ततिर्वा। शुम्भप्रभावलय भूरिविभा विभोस्ते लोकत्रये द्युतिमतां द्युतिमाक्षिपन्ति। प्रोद्यद्दिवाकरनिरन्तरभूरिसङ्ख्या दीप्ता जयत्यपि निशामपि सोमसौम्याम्। दीप्ता जयत्यपि निशामपि सोमसौम्याम्। स्वर्गापवर्गगममार्गविमार्गणेष्टः सद्धर्मतत्त्वकथनैकपटोऽस्त्रिलोक्या।